नमस्ते। अद्यतन पञ्चाङ्गं विश्वावसु संवत्सरः दक्षिणायनं शरदृतुः भाद्रपदमासः कृष्णपक्षः द्वादशी तिथि आश्लेषा नक्षत्रं गुरुवासरः सूक्तिः विद्या ददाति विनयम् विद्या ददाति विनयम् नालेज् गिव्स् ह्युमिलिटी। अद्यतन कथा मनः कथं शान्तं भवेत्। वाराणसी नगरे एकः प्रसिद्धः गुरुः वसति। एकदा कश्चन शिष्यः गुरुं पृष्टवान्, मनः कथं शान्तं भवेत् इति। गुरुः किमपि उत्तरं न दत्तवान्, परन्तु सः शिष्यम् उक्तवान्, वत्स, अहं पिपासितः, कृपया तस्मात् सरोवरात् जलम् आनय इति। शिष्यः झटिति सरोवरं प्रति गतवान्। सः तत्र कांश्चन जनान् वस्त्राणि क्षालयतः दृष्टवान्। अपि च सः एकः वृषभशकटं सरोवरं तरन्तं दृष्टवान्। एतेन कारणेन सरोवरजलं कलुषितम् अभवत्। शिष्यः चिन्तितवान्, कथम् एतत् कलुषितं जलम् अहं गुरवे दास्यामि इति। सः गुरोः समीपं गत्वा जलं कलुषितम् अस्ति, अतः पातुं न योग्यम् इति उक्तवान्। एतत् श्रुत्वा गुरुः, अस्तु, वयम् एतस्य वृक्षस्य अधः विश्रान्तिं स्वीकुर्मः इति उक्तवान्। किञ्चित् कालानन्तरं गुरुः शिष्यम् आहूय पुनः सरोवरं गत्वा जलमानय इति उक्तवान्। शिष्यः गुरोः आज्ञां श्रुत्वा सरोवरं गतवान्। इदानीं सः सरोवरे निर्मलं जलं दृष्टवान्। पङ्कः जलस्य अधः आसीत्, येन जलम् अधुना पातुं योग्यम् आसीत्। अतः सः घटे जलं पूरयित्वा गुरवे दत्तवान्। गुरुः शिष्यं पृष्टवान्, वत्स, कथम् अधुना निर्मलं जलं प्राप्तवान्? शिष्यः वदति, कञ्चन कालं यावत् सरोवरः तथैव त्यक्तः, येन पङ्कः स्वयम् अधः अगच्छत्। श्रमं विना शुद्धं जलं प्राप्तवान्। गुरुः उक्तवान्, वत्स, एवमेव जीवने अपि वर्तितव्यम्। यदा मनः विचलितं भवति तदा जलमिव किञ्चित् समयं ददातु, येन मनः स्वयं शाम्यति। कोऽपि श्रमः न करणीयः। कथा अवगता वा? प्रश्नाः। प्रसिद्धः गुरुः कुत्र वसति? प्रसिद्धः गुरुः कुत्र वसति? शिष्यः गुरुं किं पृष्टवान्? शिष्यः गुरुं किं पृष्टवान्? शिष्यः सरोवरे किं दृष्टवान्? शिष्यः सरोवरे किं दृष्टवान्? शिष्यः किमर्थं सरोवरात् जलं न आनीतवान्? शिष्यः किमर्थं सरोवरात् जलं न आनीतवान्? किञ्चित् कालानन्तरं गुरुः शिष्यम् आहूय किम् उक्तवान्? किञ्चित् कालानन्तरं गुरुः शिष्यम् आहूय किम् उक्तवान्? अधुना शिष्यः कथं निर्मलं जलं प्राप्तवान्? अधुना शिष्यः कथं निर्मलं जलं प्राप्तवान्? अन्ते गुरुः किम् उक्तवान्? अन्ते गुरुः किम् उक्तवान्? धन्यवादः।